सरस्वती वाजेभिर्वाजिनीवती धेनामभित्रियवतो गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। श्री गुरुभ्यो नमः। हरि ओम। ओमाग्ने भर्चो विहवे स्वस्तु वयन्वेन्दारास्तनुवं भुजेम मर्यन्नवन्तां प्रतिशश्चतस्रस्वयाध्यक्षेण पृतराजयेम। मम देवा विहवे सन्तु सर्व इन्द्रावन्दो मरुतो विष्णुरग्निः ममान्तरिक्षमुरुगोपमस्तु मध्यं वातः पवताङ्गामे अस्मिन् मयि देवा द्रविणमायजन्तां मय्याशीरस्तु मयि देवहूतिः दैव्याहोदारावनिजन्त पूर्वे रिष्टास्याम तनुवासु वीराः यजन्तु मम यानि हव्याकोतिः सत्या मनसो मे अस्तु ये रोमानिगाङ्गतवच्चनाहं विश्वे देवासो अधिमोचता मे। देवीश्वर्वे रुणकृणोत विश्वे देवास इह वीरयध्वम् माहास्महि प्रजया मातनोभिर्मानधामद्विजते सोमराजन् आग्निर्मण्यं प्रतिनुदन् पुरस्तादलब्धो गोपाः परिपाहिनस्त्वम् प्रत्यञ्जोयन्तु निमुतः पुनस्ते महिषाञ्चित्तं प्रबुधा विनेशतो धाता धातॄणां भुवनस्य यस्पतिर्देवगुंसवितारमभिमादिशाहम् इमै यज्ञमश्विनो बृहस्पतिर्देवाः पान्तु यजमानन्यर्धात् यजानो महिषः शर्म यकुंसदस्मिन् हवे पुरुहूतः पुरुक्षो सनः प्रजायै हर्यश्वप्रयेन्द्रमाणो रीरिषो मापराधाः येन सपत्ना अपदे भवन्त्विन्द्राग्निभ्यामवपाधामहेतान् वसवो रुद्रा आदित्या उपरि स्पृशन्मोऽग्रम् चेत्तारमधिराजमग्रन् अर्वाञ्चमिन्द्रममुतो हवामहे योगो विद्वरनिरस्वविद्यः इमन्नो यज्ञं विहवे जुरस्वास्य कुर्मो हरिवो मेदिनन्द्वा देवीं वादमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सानो मन्द्रे जमोर्जन्दुहाना धेनुर्वाघस्मानुपसुष्टुतैदो भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्धकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। यजमानस्य गोत्रोद्भवस्य कञ्चर्णगोत्रोद्भवस्य रघुनन्दनराव नामधेयः धर्मपत्न्याः मंजुला नामधेवत्याः सह कुटुम्बानाम् आयुष्याभिवृद्ध्यर्थम् आयुष्याभिवृद्धिरस्तु। यजमानस्य इष्टदेवता कुलदेवता संपूर्ण अनुग्रह प्रसाद सिद्धिरस्तु। तथास्तु। सप्तचिरञ्जीविनः अनुग्रह प्रसाद सिद्धिरस्तु। शतमानं भवति शताय पुरुषश्रेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठितं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। शतमानं भवति शताय पुरुषश्रेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। कान्ताय कल्याण निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। सालग्राम शिलावारी पापहारी विशेषतः आजन्मकृत पापानां प्रायश्चित्तं दिने दिने।